श्री नागकवच नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री ईरितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु विराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कार्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकम् वक्षस्थलम् नागयक्षः बाहु कालभुजङ्गमह उदरं धृतराष्ट्रश्च वज्रनागस्तृ पृष्ठकम् मर्माङ्गं अश्वसेनस्तु पादावश्वत रोवतु वासुकिहि पातु माम् प्राच्ये आग्नेयम् तु धनञ्जयः दक्षिणको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतिच्यन्तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यं नागभैरवः ऊर्ध्वञ्च ऐरावतो दस्थात् नागभेताळनायकः ಸದಾ ಸರ್ವತ್ರ ಮಾಂ ಪಾತು ನಾಗಲೋಕಾಧಿನಾಯಕ ಇತಿ ಶ್ರೀ ನಾಗಕವಚಸ್ತೋತ್ರ ಸಂಪೂರ್ಣ ಧನ್ಯವಾದಗಳು